श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाजेभर्वाजिनीवती धीनामभित्र्यवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ओम्। ब्रह्मविदाप्नोति। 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 आप्नोति परम्। आप्नोति परम्। आप्नोति परम्। ब्रह्मविदाप्नोति परम्। ब्रह्मविदाप्नोति परम्। ब्रह्मविदाप्नोति परम्। ब्रह्मविदा आप्नोति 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 परम्। तदेशाभ्युक्ता। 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 सत्यम्। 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 ज्ञानम्। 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 अनन्तम्। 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 ब्रह्म। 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 अनन्तं ब्रह्म। अनन्तं ब्रह्म। अनन्तं ब्रह्म। ज्ञानमनन्तं ब्रह्म। ज्ञानमनन्तं ब्रह्म। ज्ञानमनन्तं ब्रह्म। सत्यं ज्ञानमनन्तं ब्रह्म। सत्यं ज्ञानमनन्तं ब्रह्म। ब्रह्म। सत्यं ज्ञानमनन्तं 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 ब्रह्म। यो वेद निहितं। यो वेद निहितं। यो वेद निहितं गुहायाम् गुहायां गुहायां निहितं गुहायाम् निहितं गुहायां निहितं गुहायां यो वेद निहितं गुहायाम् यो वेद निहितं गुहायां यो वेद निहितं गुहायां परमे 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 व्योमन् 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 परमे व्योमन् परमे व्योमन् परमे व्योमन् गुहायां परमे व्योमन् गुहायां परमे व्योमन् गुहायां परमे व्योमन् यो वेद निहितं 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 गुहायां परमे व्योमन्। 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 Very good. यो वेद निहितं गुहायां परमे व्योमन्। यो वेद निहितं गुहायां परमे व्योमन्। यो वेद निहितं गुहायां परमे व्योमन्। सोऽश्नुते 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 सर्वान् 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 सोऽश्नुते सर्वान् सोऽश्नुते सर्वान् सोऽश्नुते सर्वान् कामान् सह कामान् सह कामान् सह सर्वान् कामान् सह सर्वान् कामान् सह सर्वान् कामान् सह सोऽश्नुते सर्वान् कामान् सह सोऽश्नुते सर्वान् कामान् सह सोऽश्नुते सर्वान् कामान् सह सोऽश्नुते सर्वान् कामान् सह। Very good. सोऽश्नुते सर्वान् कामान् सह। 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 ब्रह्मणा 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 विपश्चितेति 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 ब्रह्मणा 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 विपश्चितेति तस्माद्वा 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 एतस्मात् एतस्माद् एतस्माद् आत्मन आत्मन दात्मन एतस्मादात्मन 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 तस्माद्वा एत सी ए या ये नहीं है, it is a different, it has to be from your throat. एतस्मा तस्मा एतस्मादात्मन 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 तस्माद्वा एतस्मादात्मन तस्माद्वा एतस्मादात्मन तस्माद्वा एतस्मादात्मन आकाशः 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 संभूतः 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 महाप्राण संभूतः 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 आकाशात् संभूतः आकाशः संभूतः आकाशः संभूतः आत्मन आकाशः संभूतः आत्मन आत्मन आकाशः संभूतः आत्मन आकाशः संभूतः एतस्मादात्मन आकाशः संभूतः एतस्मादात्मन आकाशः संभूतः एतस्मादात्मन आकाशः संभूतः तस्माद्वा एतस्मादात्मन आकाशः संभूतः तस्माद्वा एतस्मादात्मन आकाशः संभूतः तस्माद्वा एतस्मादात्मन आकाशः संभूतः तस्माद्वा एतस्मादात्मन आकाशः संभूतः। Very good. तस्माद्वा एतस्मादात्मन आकाशः संभूतः आकाशः संभूतः आकाशः संभूतः तस्माद्वा एतस्मादात्मन आकाशः संभूतः। Actually, there is no pause between Akasha, but just for practice we can do it. Otherwise, etasmadatmana akashah sambhutah. एतस्मादात्मन आकाशः सम्भूतः। Very good. तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। Very good. तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। सम्भूतः, the Mahaprana, सम्भूतः। आकाशः सम्भूतः। आकाशात् वायुः। आकाशात् वायुः। आकाशात् वायुः। Here also like that Akasha ka goes still lower. See, it is not Akasha. That is any Akasha. That is a proper way of this thing as per Pathashala. Okay, as per Pratishakhya. Akashat Vayuh. Akashat Vayuh. Akashat Vayuh. आकाशाद्वायुः। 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 वायोरग्निः। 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 Beautiful, the evolution of Prithvi. No, how it has come from Akasha, Vayu has come from Vayu, Agni. The same principle is applied in Puja, Yajna. This concept is very well established in every action of Homa, Puja, Yantra, even Yantra. This Akashat Vayu, later we will see how it is there. Vayoragnihi. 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 Ragnihi nahi hai. Vayoragnihi. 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 अग्नेरापः। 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 अभ्यः। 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 पृथिवी। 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 अभ्यः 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 पृथिवी। अद्भ्यः पृथिवी। अद्भ्यः पृथिवी। अद्भ्यः पृथिवी। अद्भ्यः पृथिवी। अद्भ्यः पृथिवी। पृथिव्या ओषधयः। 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 ओषधीभ्यः। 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 अन्नम्। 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 ओषधीभ्योऽन्नम्। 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 धीभ्योऽन्नम्। धीभ्योऽन्नम्। ओषधीभ्योऽन्नम्। Very good. अन्नात् पुरुषः। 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 सवा। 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 एष। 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 A, no, it should come from your throat. एष। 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 सवा एष। सवा एष। सवा एष। पुरुषः। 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 अन्नरसमयः। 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 पुरुषोन्नरसमयः। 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 एष पुरुषोन्नरसमयः। एष पुरुषोन्नरसमयः। एष पुरुषोन्नरसमयः। स वा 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 एष पुरुषोन्नरसमयः। Exactly correct. That A, no, that is the right way of pronouncing it. Esha, okay. Tasyedameva. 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 Shiraha. Shiraha. शिरः। एव शिरः। मेव शिरः। मेव शिरः। तस्येदमेव शिरः। तस्येदमेव शिरः। तस्येदमेव शिरः। Very good. तस्येदमेव शिरः। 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 अयम्। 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 दक्षिणः। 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 पक्षः। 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 अयं दक्षिणः पक्षः। अयं दक्षिणः पक्षः। अयं दक्षिणः पक्षः। दक्षिणः पक्ष, if is that. अयं दक्षिणः पक्षः। अयं दक्षिणः पक्षः। अयं दक्षिणः पक्षः। Very good. अयं दक्षिणः पक्षः। Excellent. अयं दक्षिणः पक्षः। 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 अयमुत्तरः पक्षः। अयमुत्तरः पक्षः। अयमुत्तरः पक्षः। उत्तरः, if is there, okay. अयमुत्तरः पक्षः। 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 अयमात्मा। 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 इदम्। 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 पुच्छम्। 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 प्रतिष्ठा। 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 पुच्छं प्रतिष्ठा। पुच्छं प्रतिष्ठा। पुच्छं प्रतिष्ठा। इदं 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 पुच्छं प्रतिष्ठा। Very good. इदं पुच्छं प्रतिष्ठा। तदप्येष। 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 श्लोको भवति। श्लोको भवति। श्लोको भवति। तदप्येष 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 श्लोको भवति। This is from Aghamarshana. Agha means papa. Marshana means removal. So this Aghamarshana Sukta is chanted while we take bath, especially in the rivers. In olden days, they used to have the bath only in rivers. So prayer is offered to Varuna, Puna Aghamarshana, like that. Let the Varuna purify us. See, in that Aghamarshana Sukta, this Ardran Jvalati Jyotiraham. See, when in the rituals, you know, when you do it in a proper way, it gives you Chitta Shuddhi. Swami has uttered this. So Chitta Shuddhi means contemplation, so that your mind becomes so peace, your heart becomes so soft and pure, purifying process. Okay. Ardram. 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 Jvalati. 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 Jyoti. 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 Actually, pada vicheda is Jyotihi. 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 Ahamasmi. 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 Jyotirahamasmi. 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 Ardran jvalati. Ardran jvalati. Ardran jvalati. Jvalati jyotihi. Jvalati jyotihi. Jvalati jyotihi. Jvalati jyotihi. Jvalati jyotihi. Ardran jvalati jyotirahamasmi. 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 Jvalati jyoti. See, the dhrita is the jvalati jyoti. It is not loose. You should not leave it as a loose. Jvalati jyoti. ऐसे नहीं है. Jvalati jyotirahamasmi. Jvalati jyotirahamasmi. Ardran jvalati jyotirahamasmi. Excellent, ma. Ardran jvalati jyotirahamasmi. Ardran jvalati jyotirahamasmi. Ardran jvalati jyotirahamasmi. Ardran jvalati jyotirahamasmi. Jyotirjvalati. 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 ब्रह्माहमस्मि। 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 Jyotirjwalati Brahma. See, Jwalati Brahma. It becomes like that. Namo Brahmane, like that. Jyotirjwalati Brahmahamasmi. Jyotirjwalati Brahmahamasmi. Jyotirjwalati Brahmahamasmi. ज्योतिर्ज्वलति ब्रह्माहमस्मि। ज्योतिर्ज्वलति ब्रह्माहमस्मि। Very good. One minute. ज्योतिर्ज्वलति ब्रह्माहमस्मि। ज्योतिर्ज्वलति ब्रह्माहमस्मि। ज्योतिर्ज्वलति ब्रह्माहमस्मि। ज्योतिर्ज्वलति ब्रह्माहमस्मि। ज्योतिर्ज्वलति ब्रह्माहमस्मि। योऽहमस्मि। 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 ब्रह्माहमस्मि। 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 योऽहमस्मि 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 ब्रह्माहमस्मि। Excellent. योऽहमस्मि ब्रह्माहमस्मि। अहमस्मि। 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 ब्रह्माहमस्मि। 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 अहमस्मि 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 ब्रह्माहमस्मि। अहमेवाहम्। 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 माम्। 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 जुहोमि। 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 स्वाहा। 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 जुहोमि स्वाहा। जुहोमि स्वाहा। जुहोमि स्वाहा। मां जुहोमि स्वाहा। मां जुहोमि स्वाहा। मां जुहोमि स्वाहा। अहमेवाहं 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 माञ्जुहोमि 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 स्वाहा। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। साई।